महर्षि पतंजलि प्रणीतं योगदर्शनम्। अथ द्वितीयोऽध्यायः। साधनपादः। तपस्वाध्यायेश्वरप्रणिधानानि क्रियायोगः। समाधिभावनार्थः क्लेशतनुकरणार्थश्च। अविद्यास्मितारागद्वेषाभिनिवेशाः क्लेशाः। अविद्याक्षेत्रमुत्तरेषां प्रसुप्ततनुविच्छिन्नोदाहरणम्। अनित्याशुचि दुःखानात्मसु नित्यशुचि सुखात्मख्यातिरविद्या। दृग्दर्शनशक्योरेकात्मतेवास्मिता। सुखानुशयी रागः दुःखानुशयी द्वेषः। स्वरसवाहि विदुषोऽपि तथा रूढोऽभिनिवेशः। ते प्रतिप्रसवहेयाः सूक्ष्माः। ध्यानहेयास्तद्वृत्तयः। क्लेशमूलः कर्माशयो दृष्टादृष्टजन्मवेदनीयः। सति मूले तद्विपाको जात्यायुर्भोगाः। ते ह्लादपरितापफलाः पुण्यापुण्यहेतुत्वात्। परिणामतापसंस्कारदुःखैर्गुणवृत्तिविरोधाच्च दुःखमेव सर्वं विवेकिनः। हेयं दुःखमनागतं द्रष्टृदृश्ययोः संयोगो हेयहेतुः। प्रकाशक्रियास्थितिशीलं भूतेन्द्रियात्मकं भोगापवर्गार्थं दृश्यम्। विशेषाविशेषलिङ्गमात्रालिङ्गानि गुणपर्वाणि। द्रष्टादृशिमात्रः शुद्धोऽपि प्रत्ययानुपश्य। तदर्थ एव दृश्यस्यात्मा। कृतार्थं प्रति नष्टमप्यनष्टं तदन्यसाधारणत्वात्। स्वस्वामिशक्त्योः स्वरूपोपलब्धिहेतुः संयोगः। तस्य हेतुरविद्या। तद्भावात् संयोगाभावो हानं तदृशेः कैवल्यम्। विवेकख्यातिरविप्लवाहानोपायः। तस्य सप्तधा प्रान्तभूमिः प्रज्ञा। योगाङ्गानुष्ठानादशुद्धिक्षये ज्ञानदीप्तिराविवेकख्यातेः। यमनियमासनप्राणायामप्रत्याहारधारणाध्यानसमाधयोऽष्टावङ्गानि। अहिंसा सत्यास्ते ब्रह्मचर्यापरिग्रहायमाः। जातिदेशकालसमयानवच्छिन्नाः सार्वभौमा महाव्रतम्। शौच सन्तोषतपः स्वाध्यायेश्वरप्रणिधानानि नियमाः। वितर्कबाधने प्रतिपक्षभावनम्। वितर्काहिंसादयः कृतिकारिकानुमोदिता लोभक्रोधमोहपूर्वका मृदुमध्यादिमात्रा दुःखाज्ञानानन्तफला इति प्रतिपक्षभावनम्। अहिंसा प्रतिष्ठायां तत्सन्निधौ वैरत्यागः। सत्यप्रतिष्ठायां क्रियाफलाश्रयत्वम्। अस्तेयप्रतिष्ठायां सर्वरत्नोपस्थानम्। ब्रह्मचर्यप्रतिष्ठायां वीर्यलाभः। अपरिग्रहस्थैर्ये जन्मकथन्ता सम्बोधः। शौचात् स्वाङ्गजुगुप्सा परैर्न संसर्गः। सत्त्वशुद्धिसौमनस्यैकाग्र्येन्द्रियजयात्मदर्शनयोग्यत्वानि च। सन्तोषादनुत्तमसुखलाभः। कायेन्द्रियशुद्धिर्शुद्धिक्षयात् तपसः। स्वाध्यायात् इष्टदेवतासंप्रयोगः। समाधिसिद्धिरीश्वरप्रणिधानात्। स्थिरसुखमासनम्। प्रयत्नशैथिल्यानन्तसमापत्तिभ्याम्। ततो द्वन्द्वानविघातः। तस्मिन् सति श्वासप्रश्वासयोर्गतिर्विच्छेदः प्राणायामः। बाह्याभ्यन्तरस्तम्भवृत्तिर्देश कालसंघाभिः। परिदृष्टौ दीर्घसूक्ष्मः। बाह्याभ्यन्तरविषयाक्षेपी चतुर्थः। ततः क्षीयते प्रकाशावरणम्। धारणासु च योग्यता मनसः। स्वविषया संप्रयोगे चित्तस्वरूपानुकार इवेन्द्रियाणां प्रत्याहारः। ततः परमावस्यतेन्द्रियाणाम् इति पतञ्जलिविरचिते योगसूत्रे द्वितीयः साधनपादः।